ॐ विष्णुर्विष्णुर्विष्णुर्हरिर्हरिर्हरिः। ॐ नमः परमात्मने श्रीपुराण पुरुषोत्तमस्य विष्णोराज्ञा परवर्तमानस्याद्य श्रीब्रह्मणो नित्यप्राप्ते श्री श्वेतवाराह कल्पे देवस्वतमनन्तरे अष्टाविंशत्तमे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्गते पुण्यक्षेत्रे श्रीकेक्षेत्रे तपोवने आनन्दधामे आनन्देश्वर महादेव मन्दिरे मासानां मासोत्तमे मासे श्रावणमासे शुक्लपक्षे अष्टम्यां तौ सोमवासरे अमुक नक्षत्रे अमुक योगे अमुक करणे अमुक राशि स्थिते श्री सूर्ये अमुक राशि स्थिते चन्द्र भौम बुध गुरु शुक्र शनि एवं ग्रहागुण विशेषं विशिष्टायां सुपुण्यतो मम यजमानः स्वस्ति श्रीमान् श्री भटेल गोत्रोत्पन्नः श्री विश्राम प्रसाद सोनी पूज्य मातुः लालमणि सोनी सुपुत्र कृष्ण कुमार सोनी धर्मपत्नी वंदना सोनी पुत्री पूनम सोनी पुत्र विक्रांत सोनी ग्राम अबेद जनपद सतना मध्य प्रदेश निवासिनः आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं तथा च सर्वमंगल कामना हेतवे यः सिद्ध मुहूर्त वेलायां भगवान आनंदेश्वर शिवलिंगोपरि श्रावण सोमवार पूजरा रुद्राभिषेक कर्मणि च अहं करिष्ये। ॐ जाग्रतो दूरं देति देवं तद् सुप्तश्च तथैवेति दूरं ज्योतिकां ज्योतिरे कन्तन्मे मनः शिव संकल्प संकल्प सिद्धिरस्तु। विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। ॐ पया पृथिव्यां पयो खरीपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रतिसः सन्तु मह्यं। ॐ पुरुषा श्री भगवती सामसदा शिवाय नमः। पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि। भगवान् शां सदा शिवाय नमो नमः। पयस्नानान्ते शुद्धोदकस्नानं समर्पयामि। तदनन्तरं दधिस्नानम्। ॐ दधिग्रावणोऽकारिकं विष्णोरसशवाजिनः सुरविनोमुखाकृतप्रणायुगुङ्खितारिकता। ॐ नमः सम्भवाय मयो भवाय च नमः शङ्कराय च महेश्वराय च शिवाय च शिवतराय च। दधिस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। भगवान् शां सदाशिवाय नमो नमः। तदनन्तरं घृतस्नानम्। ॐ घृतं मिमिक्षै घृतमस्य योनि घृतेषु घृतमस्य अनुपदमावह मातृ स्वाहा घृतं गृहवक्ष्यभ्यं मा। ॐ भूर्भुवस्वः श्री भगवती सां सदाशिवाय नमः। घृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे शरणे सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्मिन् सन्निधं कुरु। तदनन्तरं मधुस्नानम्। ॐ मधुवातारितायते मधुक्षरन्ति सिन्धवः माध्वेन्नः सन्तो खदेः मधुनक्तमुतो ससो मधुमतपार्थिवगुं रजं मधुध्योरस्तु नः पिता। मधुस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे शरणे सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृहीतां श्री भगवते सां सदाशिवाय नमः। तदनन्तरं शर्करास्नानम्। ॐ हरिः ॐ। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मृवारुकम्यबन्धनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकम्यबन्धनान् मृत्योर्मुक्षीयमामृतात्। भूर्भुवस्वः श्री भगवते सां सदाशिवाय नमः। शर्करास्नानं समर्पयामि। शर्करास्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं पञ्चामृतस्नानम्। ॐ पञ्चनद्यः सरस्वतीमपि सश्रुतसा सरस्वती तु पञ्चधा सोदेशे भवत्सलिता। ॐ भूर्भुवस्वः श्री भगवते सां सदाशिवाय नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते पुनः शुद्धोदकस्नानं समर्पयामि। ॐ नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च शिवाय च शिवतराय च। ॐ हरिः ॐ। गङ्गे शरणे शिवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यताम्। ॐ भूर्भुवस्वः श्री भगवते सां सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। श्रीश्याम सदाशिवार्पणमस्तु। ॐ विष्णवे नमः, विष्णवे नमः, विष्णवे नमः।